मां बाण इवे शुधिं आवीरो जायतां उत्तरस्ते दशमास्यः करोमिते प्राजापत्यो मागर्भो यो निमेतुते अनोना पूर्णो जायताम् अशलोनो पिशाचधीतः पुमांस्ते पुत्रो नारी अम्बुमाननु जायताम् तानि भद्राणि बीजानि वृषभा जनयन्तु ते यानि भद्राणि बीजानि वृषभा जनयन्ति नः तैस्त्वं पुत्रान् विन्दस्व सा प्रसूर्धेनुका भव समृद्ध्यतां मय्याम् अपराजितमेव मे यं कामं कामये देव तं मे वायो समर्थय अग्निरैतु प्रथमो देवतानां सोऽस्यै प्रजां मुञ्चतु मृत्युपाशात् तदयं राजा मुर्णोऽनुमन्यताम् यथेयं स्त्री पौत्र अघन्नरोदात् इमामग्निस्त्रायताम् गार्हपत्यः प्रजामस्यै नयतु दीर्घमायुः अशून्योपस्थाय जीवतु माता पौत्रमानन्दमभिप्रबुध्यतामियाम् माते गृहे निशिघोष उत्था दन्यत्र त्वदृदत्यः संविशन्तो मा त्वं विकेशुरव आवधिष्ठा जीवपत्नी पतिलोके विराज पश्यन्ति प्रजां सुमनस्य माना अप्रजास्वां पुत्रां मृत्युं पाप्मानमुत वाघां शीर्ष्णस्रजमिवां मुञ्चद्विशद्भ्यः प्रतिमुञ्चामि पाशाम् देवकृतं ब्राह्मणं कल्पमानन्ते न हन्मि योनिषदः पिशाचान् क्रव्यादो मृत्यो न धरान् पातयामि कदजीवन्तु पुत्राः ॐ यत्ते सुषेमे हृदये हितमान्तः प्रजापातौ मन्येऽहं मां तद्विद्वांसम्
अहं पौ